प्रभु नंद कुमारो में स्वामिनी वृषभानुजा कृतार्थोऽहं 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 न संशयः। ओम नमो भगवते वासुदेवाय। चतुर्थ स्कंदः चतुर्थोऽध्यायः। मैत्रेय उवाच एतावदुक्त्वा वीररामशङ्करः पत्न्यङ्गनाशं युभयत्र चिन्तयन् सुहाद्रच्छुः परिशङ्किता भवान् निष्क्रामति निर्विशति द्विधाशशा। सुहृद्रच्छा प्रतिघात दुर्मनः स्नेहाद्रुदत्त श्रुकलाति विह्वला भवं भवान्य प्रतिपूरुषं रुषा प्रदच्छति वै क्षतिजात वेपतुः ततो विनिश्वस्य सतीं विहाय तं शोकेन रोषेण च दूयता हृदा पित्रोरगास्त्रैण विमूढधीर्गृहान् प्रेम्णात्मनोयोर्धमदात् सतां प्रियः तामन्वगच्छन् द्रुतविक्रमां शतीम् एकां त्रिनेत्रानुचरः सहस्रशः सपार्षदयच्छामणिमन्मदादयः पुरो वृषेन्द्रास्तरशा गतव्यथः तां सारिका कन्दुकदर्पणाम्बुज श्वेतातपत्रव्यजनास्त्रगादिभिः गीतायनैर्दुन्दुभिशङ्खवेणुभिर्वृषेन्द्रमारोप्य विटङ्किताययुः आब्रह्मघोषोर्जितयज्ञवैशसं विप्रर्षिजुष्टं विबुधैश्च सर्वशः मृदार्वय काञ्चनदर्वचर्मभिर्निसृष्टभाण्डं यजनं समाविशात् तमागतां तत्र न कश्चनाद्रियद् विमानितां यज्ञकृतो भयाज्जनः ऋते स्वसर्वैर्जननीं च सादरः प्रेमाश्रुकण्ठ्यः परिसस्वजुर्मुदा सौन्दर्यसम्प्रश्नसमर्थवार्तया मात्रा च मात्र स्वस्रभिश्च सादरं दत्तां सपर्यां वरमासनं च सा नादत्त पित्रा प्रतिनन्दिता सती अरुद्रभागं तमवेक्ष्य चाध्वरं पित्रा च देवे कृतहेलनं विभौ अनाद्रता यज्ञसदस्य धीश्वरी चुकोपलोका निवदच्छतीरुषा जगर्हसामर्षविपन्नया गिरा शिवद्विषं धूमपथश्रमस्मयं स्वतेजसा भूतगणान् समुत्थितान् निगृह्य देवी जगतोऽभिसृण्वतः देव्युवाच नयस्य लोकेऽस्त्यतिशायनः प्रियः तथा प्रियो देहभृतां प्रियात्मनः तस्मिन् समस्तात्मनि मोक्तवैरके ऋते भवन्तं कथमः प्रतीपयेत् दोषान् परेषां हि गुणेषु साधवो गृह्णन्ति केचिन्न भवादृशा द्विज गुणाश्च फल्गुन् बहुलीकरिष्णवो महत्तमास्ते स्वविदद्भवानघम् नाश्चर्यमेतद्यदसत्सु सर्वदा महद्विनिन्दा कुलपात्मवादिषु शीर्षं महापुरुषपादपांशुभिः निरस्ततेजः सुतदेव शोभनं यद्वत्सरं गामगिरेरितं नृणां सकृत्प्रसङ्गादगमाशु हन्ति तत् पवित्रकीर्तिं तमलङ्घ्य शासनं भवान् अहो द्वेष्टि शिवं शिवेतरः
यत्पादपद्मं महतां मनोलिभिः निसेवितं ब्रह्मरसासवार्थिभिः लोकस्य यद्वर्षति चास्य सोऽर्थिनः तस्मै भवान् द्रुह्यति विश्वबन्धवे। किं वा शिवाख्यमशिवं न विदोस्त्वदन्ये ब्रह्मादयस्तमवकीर्य जटाश्मशाने तन्माल्यभस्म न कपाल्यवसत्पिशाचैर्ये मूर्धभिर्दधति तच्चरणावसृष्टम् कर्णौ पिधाय निर्याद्यदकल्प ईशे धर्मा वितर्य शृणभिर्नभिरस्यमाने छिन्द्यात् प्रसह्य रुशतीम् असतीं प्रभुश्चे जिभ्यामसूनपि ततो विसृजेत् स धर्मः। अतस्तवोत्पन्नमिदं कलेवरं न धारयिष्ये सितकण्ठगर्हिणः जग्धस्य मोहाद्धिविशुद्धिमन्धशो जुगोप्सितस्यो धरणं प्रचक्षते न वेदवादाननुवर्तते मतिः स्व एव लोके रमतो महामुनेः यथा गतिर्देव मनुष्ययो पृथक् स्व एव धर्मेण परं क्षिपेत्थितः कर्म प्रवृत्तं च निवृत्तमप्यतं वेदे विविच्यो भयलिङ्गमाश्रितं विरोधि तद्योगपदैककर्तरि द्वयं तथा ब्रह्मणि कर्म नर्च्छति। मा वः पदव्य पितरस्मदास्थिता या यज्ञशालासु न धूमवर्त्मभिः तदन्नतृप्तैरसुभ्रद्भिरीडिता अव्यक्तलिङ्गा अवधूतसेविता नैतेन देहेन हरे कृतागसो देहोद्भवेनालमलं कुजन्मना व्रीडा ममाभूत् कुजन प्रसङ्गत तज्जन्मधिज्ञो महतामवध्यकृत् गोत्रं त्वदीयं भगवान् वृषध्वजो दाक्षायणीत्याह यदा सुदुर्मनः व्यपेत नर्मस्मितमासु तद्ययं व्युत्सच्छ एतत् कुळपं त्वदङ्गजम्। मैत्रेय उवाच इत्यध्वरे दक्षमनूद्य शत्रुहन् छितावदूचीं निससाद शान्तवाक् स्पृष्ट्वा जलं पीतदुकूलसंवृता निमील्य द्रग्योगपथं समाविशत् कृत्वा समाना वनिलौजिताशना सोदानमुत्थाप्य च नाभिचक्रतः शनैर्हृदि स्थाप्य धियोरसि स्थितं कण्ठाद् भ्रुवोर्मध्यमनिन्दितानयात् एवं स्वदेहं महतां महीयसां मुहुः समारोपितमङ्कमादरात् जिह्वासति दक्षरुषा मनस्विनी दधार गात्रे स्वनिलाग्निधारणाम् ततः स्वभर्तुश्चरणाम्बुजाशवं जगद्गुरुश्चिन्तयति न चापरं ददर्श देहो हतकल्मषः सती सद्य प्रज्ज्वालसमाधिजाग्निना तत्पश्यतां खे भुवि चाद्भुतं महत् हाहेतिवाद सुमहान् जायत हन्त प्रिया दैवतमस्य देवी जहावसूङ्केन सती प्रकोपिता अहो अनात्म्यं महदस्य पश्यत प्रजापतिर्यस्य चराचरं प्रजः जहावसून्यद्विमतात्मजा सतीं मनस्विनीमानमभीक्ष्णमर्हति सोऽयं दुर्मर्षहृदयो ब्रह्मदुक् लोकेऽपकीर्तिं महतीमवाप्स्यति यदङ्गजां स्वां पुरुषद्विडुध्यतां
न प्रत्यसेधन्मृतये पराधतः वदत्येवं जने सत्या दृष्ट्वा सुत्यागमद्भुतं दक्षं तत्पार्षदाहन्तुम् उदतिष्ठन्नुदायुधाः तेषामापततां वेगं निशाम्य भगवान् भृगुः यज्ञग्नेन यजुषा दक्षिणाग्नौ जुहावः उदर्युणायूयमाने देवा उत्पेतुरोजसा ऋभवो नाम तपसा सोमं प्राप्तः सहस्रशः तैरलाता युधैः सर्वे प्रमताः सह गुह्यकाः हन्यमाना दिशो भेजुर्सद्भिर्ब्रह्म तेजसा। इति जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे सती देहोत्सर्गो नाम चतुर्थोत्सवः। श्रीकृष्णार्पणम् अस्तु। ओं नमो भगवते वासुदेवाय।